तस्सा भगवतो अरहतो सम्मा सम्बुद्धस्सा नमो तस्सा भगवतो अरहतो सम्मा सम्बुद्धस्सा नमो तस्सा भगवतो अरहतो सम्मा सम्बुद्धस्सा बुद्धं शरणं गच्छामि धम्मं शरणं गच्छामि संघं शरणं गच्छामि द्वितीयापि बुद्धं शरणं गच्छामि द्वितीयापि धम्मं शरणं गच्छामि द्वितीयापि संघं शरणं गच्छामि तृतीयापि बुद्धं शरणं गच्छामि तृतीयापि धम्मं शरणं गच्छामि तृतीयापि संघं शरणं गच्छामि पाणातिपातवैरमणि सिक्खापदं समाधियामि अदिन्नदाना वैरमणि सिक्खापदं समाधियामि कामेषु मिच्छाचारा वैरमणि सिक्खापदं समाधियामि मोषावादा वैरमणि सिक्खापदं समाधियामि सुरामेरया मद्यापमादट्टाना वैरमणि सिक्खापदं समाधियामि బాసిపెట్లేసి కూర్చోండమ్మా మీరు బాసిపెట్లేసి కూర్చోండి బాసిపెట్లేసి కూర్చోండి इति विशो भगवा अरह सम्मा सम्बुद्धो इत्याचरण संपन्नो सुगधो लोकविधु अनुत्तरो पुरुष धम्म सारदि सत्तादेव मनुष्याणां बुद्धो भगवाति बुद्धं यावज्जीवितं शरणं गच्छामि ये च बुद्ध अतीत च ये च बुद्ध अनागत पच्चपन्नाय च बुद्ध अहं वन्दामि सपदा नत्ति मे शरणम् अन्यं बुद्धो मे शरणं वरं ये तेना सत्यवध्येन होतु मे जय मङ्गलम् उत्तमङ्गेन वन्देऽहं पादपञ्चशिरोवृतं बुद्धायो कलितो दोषो बुद्धं कमतुतमम् रतनमलोके विद्यति विविधापदो रतनं बुद्ध सममुनत्ति तस्माशोत्ति भवन्तु ते यो सन्निसिन्नवरबोधिमूले मारंससेन महिति विजत्तो सम्बोधि अनन्तज्ञानो लोकोत्तमे प्रणमामि बुद्धं स्वाकातो भगवातदम्मो सन्धिट्टिको अकालिको यः पस्सिको उपनायको पच्चत्तं वेदिदभ्यो विन्यो हीति धम्मं यावज्जीवितं शरणं गच्छामि ये च धम्म अतीत च ये च धम्म अनागत पच्चपन्नाय च धम्म अहं वन्दामि सपदा नत्ति मे शरणम् अन्यं धम्मो मे शरणं वरं ये तेन सत्यवध्येन होतु मे जय मङ्गलम् उत्तमङ्गेन वन्देऽहं धम्मं च द्विविधं वरं धम्मायो कलितो दोषो धम्मं कमतुतमम् यङ्किञ्चिरतनमलोके विद्यति विविधापदो रतनमुदम्म सममुनत्ति तस्माशोत्ति भवन्तु ते अट्टागिको आर्यपदो जननं मोकपवेश उजुकोवमग्गो धम्मो आयनन्तो करोवनतो नियानिकोतं पनमामि धम्मम् सुपटपन्नो भगवतो सावक संघो उचपटपन्नो भगवतो सावक संघो न्यायपटयपन्नो भगवतो सावक संघो सावीचटपन्नो भगवतो सावक संघो यददम सत्तारी पुरुष युगानि अट्टपूरिष पुखल यास भगवतो सावक संघो आहुनेयो पाहुनेयो दक्षिणेयो अंजलि करणेयो अनुत्तरं पुण्यकेतं लोकशान्ति संघं यावज्जीवितं शरणं गच्छामि ये च संघ अतीत च ये च संघ अनागत पच्चपन्नाय च संघ अहं वन्दामि सपदा नत्ति मे शरणम् अन्यं संघो मे शरणं वरं ये तेन सत्यवध्येन होतु मे जय मङ्गलम् उत्तमङ्गेन वन्देऽहं संघं च द्विविधं वरं संघायो कलितो दोषो संघं कमतुतमम् यङ्किञ्चिरतनमलोके विद्यतो विविधापदो रतनमु संघ सममुनत्ति तस्माशोत्ति भवन्तु ते संघो विशुद्धवरदिक्खनीयो संसिन्द्रियो सत्त्वमाल
यस्य हीनो गुणे किलिके समद्विपदो अनासवातो पनमामि संघम् वर्णगन्धा गुणोपेतं यातं कुसुम संतति पूजयामि मुनिन्दस्य श्रीपाद सरोरिः पूजयामि बुद्धं कुसुमेन नेन पुण्येन मित्रेण लाभामि मोक्षं पुष्पं मिलायते दायदम्मो कायो तदायता विनाशभावं गणसारपदित्येन धूपेन तमदंसिना तिलोकदीपं सम्बुद्धं पूजयामि तमोनदं सुगन्धिकाय वदनम् अनन्तगुणगन्धेन सुगन्धेन हम गन्धेन पूजयामि तदागता गन्धसंभारयुक्तेन धूपेन हम सगन्धिन पूजयामि पूजनीयं पूजा भजनमुत्तमम् विपत्ति पट्टि विहाय सप्प संपत्ति सिद्धिया सप्पे रोग विनाशाय सप्पे दुःख विनाशाय सप्पे भयं विनाशाय भवतीकायि बोधायकं वन्ते अनुग्रहत्वा परितं वृद्धमङ्गलं नमो बुद्धाय नमो धम्माय नमो संघाय साधु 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 అమ్మ అందరూ పువ్వులు తీసుకోండి దగ్గరికి వచ్చాను నూతన వధువరులు మీరు దగ్గర ఉన్నారు అమ్మ దండం పెట్టుకోండి తల్లి మీరందరూ ఆశీర్వదించండి దండం పెట్టుకుని ఉండాలి వధూవరు సుఖీ హోంతు వధూవరు సుఖీ హోంతు వధూవరు సుఖీ హోంతు సబ్బే సత్తా సుఖీ హోంతు సబ్బే సత్తా సుఖీ హోంతు ఓం మణి పద్మేహం ఓం మణి పద్మేహం ఓం మణి పద్మేహం సబ్బే సత్తా సుఖీ హోంతు భవతు సప మంగళం రకంతు సపదేవత సప బుద్ధానుభవేన ధమ్మానుభవేన సంఘానుభవేన సదా శోత్తి భవంతు తే సాధు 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 నిల్చోండమ్మ